पार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम्। श्रीईश्वर उवाच वृत्तोत्फुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुम् उग्रं नमाम्यहम्। सर्वैरवध्यतां प्राप्तं सबलौघं दिते सुतं नखाग्रैशकलीचक्रे यस्तं वीरं नमाम्यहम्। पदावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम्। ज्योतिंष्यर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महासटं महादंष्ट्रं तन्नृसिंहं नमाम्यहम्। यन्नाम स्मरणाद्भीता भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहम्। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामानश्नुते तं नमाम्यहम्। दासभूता स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दास इति मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेतस्य श्रेर्विद्यायुश्च वर्धते।